संस्कृत सुधा सेवेभ्यः प्रियदर्शकेभ्यः नमस्कारः। वार्तावल्याश्च नूतनेऽस्मिन् अङ्के स्वागतम्। अहमस्मि ऋचा। वार्तावली रसलुब्धाः दर्शकगणाः अमन्दम् आनन्दसन्दोहम् आदाय उपस्थितोऽहं सुनील जोशी। सुनील, साम्प्रतं न केवलं भवान् अपि तु निःशेषमपि राष्ट्रम् आनन्दसन्दोहे निमज्जितमेव प्रतिभाति। नूनं निर्मलभारतस्य निर्मितये अवैधधननिर्मूलनं ननु आवश्यकम्। अनेन च सच्छीलाः नागरिकाः सन्तुष्यन्ति। सन्तोषः एव परमं धनम्। अद्य तु सुभाषितमपि सन्तोषमेव संकीर्तयति। सन्तोषामृततृप्तानां यत् सुखं शान्तिरेव च न च तद्धनलुब्धानाम् इतश्चेतश्च धावताम्। संतोष रूपी अमृत से संतुष्ट मनुष्यों को जो सुख और शांति मिलती है, वो धन के लोभ से इधर उधर भटकते हुए मनुष्यों को कदापि नहीं मिल सकती। Contentment is like a nectar which gives such a bliss and peace to its beholder, never available to those driven by greed for money. सत्यवचनमिदं यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। तर्हि दर्शकाः, सन्तोषभावमेव मनसि निधाय अग्रेसरामः प्रवाहि वार्ताः प्रति। प्रधानमन्त्री नरेन्द्र मोदी प्रत्यपादयत् यत् प्रशासनस्य आगामि प्रहारलक्ष्यं नाम शून्य सम्पदो भविष्यन्ति। गोवा राज्ये टुयिं वैद्युताणविकनगरस्य गोवा पोतनिर्माणपत्तनस्य तृतीय चरणस्य च शिलान्यासानन्तरं लोकान् सम्बोधयन् असौ व्याहरत् यत् भ्रष्टाचारम् उत्पाटयितुमेव 14-द्विसहस्रतमे वर्षे लोकैः तदीय प्रशासनं निर्वाचितम्। वित्तमन्त्री अरुण जेटली व्यज्ञापयत् यत् रिजर्व बैंकं पर्याप्त धनराशिं सन्धत्ते। लोकैः पुरातनमुद्राणां विनिमयार्थं त्वरा नैव विधेया, यतोहि एतदर्थं डिसेम्बर मासस्य 30 दिनं यावत् अवधिः अनुमतोऽस्ति। राष्ट्रपतिना प्रणव मुखर्जिना नवदिल्ल्यां 36 भारतीय अन्ताराष्ट्रिय व्यापारमेलकम् उद्घाटितम्। मेलकेऽस्मिन् 24 देशानां 80-200 प्रायाः समवायाः सहभागिनः सन्ति। जम्मूकश्मीरे 10-12 कक्षयोः वार्षिकपरीक्षाः आरब्धाः। परीक्षाणां सुष्ठु सञ्चालनार्थं समुचितप्रबन्धाः विहिताः। अक्टोबर् मासे सामान्य विक्रयमितौ न्यूनता आपन्ना। इयं विक्रयमितिः अपचीय 14.2% अवर्तत। 48 अखिल भारतीय प्राच्य विद्यासम्मेलनम् उत्तराखण्ड विश्वविद्यालयस्य पतञ्जलि विश्वविद्यालयस्य च संयुक्त प्रयासपूर्वकं हरिद्वारे समायोजितम्। एतन्मासे 12-14 दिनाङ्कपर्यन्तं समायोजितेऽस्मिन् सम्मेलने विद्वद्भिः शोधच्छात्रैश्च विविधविषयेषु शोधपत्राणि प्रस्तुतानि। वाराणस्यां देवदीपावली पर्व गंगा महोत्सवश्च सोल्लासमामानितौ। कार्तिकमासीये महोत्सवेऽस्मिन् गंगातटे सायंकाले संगीतकार्यक्रमः आयोज्यते। सकलकलुषभङ्गे स्वर्गसोपानसङ्गे भरणतरतरङ्गे देवी गंगे प्रसीद प्रसीद। सद्यस्तन प्रमुख घटनाक्रमेषु शासनिक निर्णयः एकः अतिमहत्वपूर्णः। तच्चाधिकृत्य प्रशासनेन 501 रूप्यकमूल्यात्मिकाः मुद्राः मोघीकृताः। एवं वस्तुतः भ्रष्टाचार, आतंकवाद, अवैध धन संचयादि दुष्प्रवृत्तीनां निर्मूलनमेव तत्र हेतुः प्रस्तूयते। तद्विषयकं वृत्तमेकम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना 501 रूप्यकात्मिकानां मुद्राणां प्रचलन प्रतिबन्धं प्रवर्त्य भ्रष्टाचारावैधधन विभीषिकातो भारतं पाशमुक्तं विधातुं महानेकः पदन्यासो विहितः। यद्यपि प्रयासोऽयं किञ्चित् असुविधाकरः अनुभूयते, तथापि एषः पदन्यासः देशहितार्थं प्रदीर्घ प्रभावकः सेत्स्यति। अप्रैल से इकोनॉमी बहुत तेज से आगे बढ़ सकता है। ये शॉर्ट टर्म डिफिकल्टी जो है वो इनोवेटेबल है,
ये होगा, होना ही है। गवर्नमेंट का फाइनेंस ठीक होगा, गवर्नमेंट इंफ्रास्ट्रक्चर इन्वेस्टमेंट ज़्यादा कर सकते हैं, फिस्कल से डेफिसिट कम होगा, बैंक इंटरेस्ट कम होगा। समाजस्य निखिलवर्गैः लोकैः शासनिकः निर्णयोऽयं सुतराम् अभिनन्दितः। लोग ये मानते हैं कि नरेंद्र मोदी जी का जो फैसला है पूरी जनता के लिए, खासतौर से गरीबों के लिए बहुत ही जबरदस्त है। उनका निर्णय हम लोग सर्वोपरि मानते हैं। लाइन में लगना है तो हम लोग लगेंगे। सामान्य प्रजानां कष्टक्लेशं निवारयितुं प्रशासनेन विशेषव्यवस्थाः विहिताः। विवाहमङ्गलम् आयोजयितुं कामाः 2.5 लक्षरूप्यकमितं धनराशिम् अधिगन्तुं शक्नुवन्ति। सममेव विपणिकेन्द्रेषु व्यापारिभ्यः कृषिबलेभ्यश्चापि सौकर्यम् उपपाद्यते। शस्यण्यं पणीकृत्य सम्प्रति कृषकाः 25,000 रूप्यकाणि आदातुम् अर्हन्ति। एवमेव विपणन व्यापारिणो अपि प्रतिसप्ताहं प्रवर्तमानलेखाभ्यः 50,000 रूप्यकाणि आदातुम् अर्हन्ति। नित्योपयोगी वस्तूनां क्रयणाय काठिन्यं मा स्यात् इति अवधाय प्रशासनेन कतिपयोपायाः घोषिताः। नवम्बर मासे 24 दिनं यावत् शासनिक रुग्णालय, शिलातैलस्थात्र, शासनिक दुग्ध विक्रयकेन्द्रेषु, रेल बस विमान परिवहन स्थात्रेषु च पुरातन्यः 500 रूप्यकात्मकाः मुद्राः स्वीकर्तुं व्यवस्थितमस्ति। इमांश्च निर्देशान् अनुसृत्य येषु स्थानकेषु इमाः पुरातनमुद्राः स्वीक्रियन्ते। प्रायशः स्थलेषु क्रियाकलापाः सामान्यतया प्रवर्तन्ते। भारतीय राष्ट्रीय राजमार्ग प्राधिकरणेन नवम्बर मासे 24 दिनं यावत् देशे सकलेषु मार्गशुल्कस्थात्रेषु शुल्कं नैव आदातुं घोषितम्। लोकेभ्यः निर्णयोऽयं महानुपकारकः परिज्ञायते। वार्ताकक्षीयं विवरणं डीडी न्यूज़। ऋचे त्वया उक्तमासीत् सन्तोष एव परमं धनं, परं मम मते विद्यार्जनाय न केनचिदपि कथमपि सन्तुष्टेन भाव्यम्। जानेऽहं किं सङ्केतयति भवान्। ज्ञानार्जनक्षेत्रे भूयो भूयः कृतश्रमः संस्कृत-फारसी भाषयोः गहनाध्येता विद्वान् अद्य अस्ति अस्मदीयः तृतीयातिथिः। युवसंस्कृत विद्वद्भ्यः उपकल्पितेन महर्षि बादरायण व्यास सम्मानेन सभाजितः डॉक्टर बलराम शुक्लः अत्र उपस्थितोऽस्ति। येन कपोल तलं युगलं विधिना तव पाटलितं विहितम्। संस्कृत जगति युव विद्वत् सुवरेण्यः संस्कृत व्याकरण भाषा विज्ञान विशारदः बहुभाषा प्रवीणः संस्कृत कविषु प्रथित यशाः गहनानुसंधाता च विराजते डॉक्टर बलराम शुक्लः। बिमन रसौंद नसीमे सहर सलाव में अली बरहमनम के शुदम चून अजम गुलाव में अली। ज्ञानदानस्य पुण्यकार्यं विदधानः विद्वान् एषः प्रतिष्ठितेन महर्षि बादरायण व्यास सम्मानेनापि गौरवान्वितोऽस्ति। वर्ष 2013 के लिए महर्षि बादरायण व्यास सम्मान प्राप्तकर्ता संस्कृत विद्वानों के नाम है डॉक्टर बलराम शुक्ल। संस्कृत पारसीक भाषयोः पटुत्वेन ईरान देशेऽपि लब्धकीर्तिः बहुमान भाजकश्च डॉक्टर बलराम शुक्लः अद्य संवादाय अस्मदीय विशेषातिथिरूपेण अत्र उपस्थितोऽस्ति। वार्तावली पक्षतः भवते स्वागतं व्याहरामि। महोदय, भवान् न केवलं संस्कृतभाषायाम् अपि तु फारसी भाषायाम् अपि निष्णातः। कथं कारं साम्यं भजेते एते भाषे? वस्तुतः संस्कृतपारसीकभाषयोः यः सम्बन्धः वर्तते सः नैकसहस्राब्दव्यापी वर्तते। अस्तु। वस्तुतः एतयोः मूलम् एकमेव आसीत्। वस्तुतः संस्कृतं प्राचीनतमा भाषा वर्तते, पारसीकभाषा आधुनिकी भाषा अस्ति। तथापि पारसीकभाषायाः यत् प्राक्तनी काचित् मूलभाषा आसीत् अवेस्ता इति भाषा, सा संस्कृतभाषया वैदिकसंस्कृतभाषया सह अत्यन्तं साम्यं भजते। यथा सम्बन्धवाचिनः शब्दाः अथवा संख्यावाचिनः शब्दाः, मातृशब्दः यथा मातर् वर्तते तत्र मादर् वर्तते, अत्यन्तम् एतत् प्रायेण सर्वदा उदाहरणानि दीयन्ते। प्रायेण 350 शब्दाः तादृशाः विद्यन्ते ये एतयोः भाषयोः
सादृश्यं भजन्ते। महोदय, भवता तु पारसीकभाषायाः बहूनि काव्यानि संस्कृतभाषया अनूदितानि, तदधिकृत्य किमपि विज्ञापयतु। संस्कृतस्य क्षेत्रे मया शोधकर्म परिसमाप्य पारसीकभाषायाः अध्ययने व्यापृतमासीत्। वस्तुतः पारसीकभाषायाः यत् साहित्यं विद्यते तत् अत्यधिकं मनोहारि अस्ति। तत्र ये कवयः विद्यन्ते तेषां कवीनाम् अस्माकं संस्कृतेतरसाहित्येषु अथ च संस्कृतसाहित्ये अपि महान् तेषां प्रभावः विद्यते, दृश्यते। यथा जलालुद्दीन् रूमी वर्तते विश्वप्रसिद्धः कश्चन रहस्यवादी कविः, अथवा हाफिज़ शिराज़ी वर्तते, अथ च भारतीयाः अपि कवयः सन्ति ये पारसीके कवयन्ति स्म, यथा बेदिल् देहलवी वर्तते। तत्र समच्छन्दस्कः अनुवादः मया विहितः वर्तते, सः अधुना श्राव्यते। अहं प्रथमं पारसीकं पठामि येन भवतां पुरतः एतत् स्पष्टं भवेत् यत् उभयोः अपि यत् छन्दः प्रयुक्तं तत् समानमेव अस्ति। बिश्नवज़ नई चून हिकायत मी कुनद वज़ जुदाई हा शिकायत मी कुनद खज़ नईस्तान था मरा बुब्रीद अंद वज़ नफ़ीरम मर्दुज़न नालीद अंद सीने खाहम शरह शरह अस्फिराक था बेगूयम शरह दर्दे इश्तियाक। अस्य छन्दसः संस्कृतेन तेनैव छन्दसा अनुवादः कश्चन विहितः। श्रूयतां वंशी गलाद् वंशी कथा कथ्यमाना विप्रयोगाणां व्यथा वंशिकारण्याद् यतो मां लूनवान् सर्वलोकः कण्ठतो मे दूनवान् तद्वियोगैश्छिन्न भिन्नं मन्मनः स्याद्यथोद्वेगं ब्रवीत्वेतज्जनः येन केनापि स्वमूलाद् भ्रश्यते तेन भूयो योगमार्गोन्विष्यते। उभयत्रापि फाइलातुन फाइलातुन फाइलुन छन्दः, अत्र यमाता राजभा छन्दः वर्तते। संस्कृतकविषु भवान् प्रथितयशाः, संस्कृतकवितायाः वार्तमानिकं परिदृश्यं कीदृशम् इति विज्ञापयतु। संस्कृतभाषायाः साहित्यं वेदेभ्यः एव प्रवर्तते, निरन्तरं प्रवर्तमानं किञ्चित् साहित्यं वर्तते संस्कृतभाषायाः। एतद् वस्तुतः आश्चर्यं विश्वस्य यत् एतस्यां भाषायां कविता भवति। अधुनापि तैरेव छन्दोभिः तेष्वेव विषयेषु कविता अधुनापि भवति, तर्हि अत्यन्तं समृद्धं परिदृश्यं वर्तते अधुनापि संस्कृतकवितायाः। सामान्यतया वयं यदि पश्यामः तर्हि संस्कृतस्य क्षेत्रे वर्तन्ते कवयः तादृशाः अपि ये व्यासवाल्मीकिवद् कवयन्ति। अस्माकं देशे तादृशाः सौभाग्यात् कवयः विद्यन्ते, अथ च तादृशाः अपि कवयः विद्यन्ते ये हिंदी बांग्ला इत्यादि साहित्येभ्यः अपि स्पर्धां कर्तुं शक्नुवन्ति। महोदय, स्वीयं कामपि रचनाम् अस्मान् अपि श्रावयतु। काचित् रचना वर्तते प्रहर्षिणी छन्दसि। अस्तु। निटिलतटे पटीरचर्चा सर्वांगं मलय जगन्धवन्द्यमानं किं भूयो निटिलतटे पटीरचर्चा संजाता मम धमनी ससूत्रजाला संशीर्णा पुनरुपवीतसूत्रतः किम्। महोदय, ज्ञानपरक साक्षात्काराय भवते पुनरेकवारं भूरिशः धन्यवादाः। भवद्भ्यो धन्यवादाः सर्व आवार्तावली पक्षेभ्यः। अहो, फारसी भाषया सह संस्कृतस्य सम्बन्धः मन्ये अव्यया इयं संस्कृतभाषा। ऋचे अव्ययशब्देन स्मराम्यहं संस्कृतभाषायाम् अव्ययप्रयोगविषये। किमेतद् स्मर्यते? अवलोकयतु अत्र। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृतशिक्षणकक्षायां भवतीनां च हार्दं स्वागतं। साम्प्रतं दिग्बोधक अव्ययानाम् अभ्यासः। उपरि व्यजनम् उपरि कुत्र व्यजनम् अधः भूमि कुत्र भूमिः मम पुरतः कक्षा मम पुरतः कुत्र कक्षा मम पृष्ठतः चित्राणि कुत्र चित्राणि पृष्ठतः बहु सम्यक्। मम वामतः नन्दरामः मम वामतः मम दक्षिणतः भूमिका कुत्र नन्दरामः
वामतः नन्दरामः कुत्र भूमिका बहु शोभनं गच्छन्तु पुस्तकस्य उपरि फलं कुत्र अस्ति फलं पुस्तकस्य फलस्य अधः पुस्तकं पुस्तकं कुत्र भवान् अत्र आगच्छतु भवतः किं नाम मम नाम सब्यसाची एषः सब्यसाची एषः अस्य उपरि केशः अस्य कुत्र केशः अस्य अधः उपानः द्वयम् उपानः कुत्र उपानः द्वयम् भवत्याः किं नाम मम नाम प्रज्ञा एषा प्रज्ञा भवत्याः किं नाम मम नाम हेमलता एषा हेमलता प्रज्ञायाः पुरतः हेमलता प्रज्ञायाः कुत्र हेमलता पुरतः हेमलता भवत्याः नाम किं मम नाम आकांक्षा आकांक्षा एषा आकांक्षा प्रज्ञायाः पृष्ठतः आकांक्षा प्रज्ञायाः पृष्ठतः कुत्र आकांक्षा प्रज्ञायाः पृष्ठतः आकांक्षा भवतः नाम किं मम नाम रवि एषः रवि प्रज्ञायाः दक्षिणतः रवि प्रज्ञायाः कुत्र रवि भवत्याः नाम किं मम नाम सावित्री एषा सावित्री प्रज्ञायाः वामतः सावित्री प्रज्ञायाः कुत्र सावित्री प्रज्ञायाः वामतः सावित्री बहु शोभनं समीचीनं तिष्ठन्तु कृपया एषा हेमलता हेमलता शनैः वदति हेमलता अधुना शनैः वदति उच्चे वदतु मम नाम हेमलता बहु शोभनम् अधुना हेमलता अपि उच्चैः वदति हेमलता उच्चैः वदति हेमलता शनैः वदति हेमलता उच्चे अपि वदति शोभनम् अहं शीघ्रं गच्छामि अहं शीघ्रं गच्छामि अधुना अहं मन्दं गच्छामि अधुना अहं मन्दं गच्छामि भवान् अत्र आगच्छतु एषः पुरतः आगच्छति एषः पुरतः आगच्छति पृष्ठतः गच्छतु अधुना एषः पृष्ठतः गच्छति अधुना एषः इतः छात्रः ततः इतः छात्रः ततः छात्रः इतः छात्रः सर्वतः छात्रः सर्वतः बहु शोभनं साम्प्रतम् एकं गीतम् उपरि सूर्यः अधः अग्निः उपरि चन्द्रः अधः दीपः प्रकाशाय विकासाय प्राणिनाम् इतः वायुः ततः नीरम् क्वचित् वृष्टिः पतति मन्दम् जीवनाय सुखाय च प्राणिनाम् घना उच्चैश्च ध्वनन्ति शनैः नद्यश्च वहन्ति नीरुजाय पोषणाय प्राणिनाम् उपरि गगनम् अधः पृथिवी इतः वृक्षः ततः वल्ली वर्धनाय रक्षणाय प्राणिनाम् साम्प्रतं सम्पन्ना इयं कक्षा आगामि सप्ताहे पुनः मिलिष्यामः तावत्पर्यन्तं नमस्कारः सुनील इतः शिक्षणं ततः वार्तावली पुरतः आवां पृष्ठतः वार्तावली गणः परम् अग्रे किम् अग्रे नहि त्वं नहि त्वं माम् इति उपप्रभागः अद्य तावत् संस्मर्यते लब्धप्रतिष्ठः कलावतंसः विजयानन्दः भारतीय चलचित्रेभ्यः नूतन सुरम्य स्वरूपाधायकः गाइड ज्वेल थीफ तीसरी मंजिल च इत्यादीनाम् अतिशय लोकप्रियाणां चलचित्राणां निर्माता
सममेव गोल्डी आनंद इति नाम्ना सुविख्यातः विजयानन्दः अस्य प्रभागस्य विषयभूतोऽस्ति। हिंदी चलचित्र जगति रोमांचक चलचित्राणां निर्मितये ख्यातनामा विजयानन्दः विंशे शताब्दे 36 वर्षे गुरुदासपुरे जातः आसीत्। पहला बादल में क्या जी किसी का आंचल। चलचित्रोद्योगे लब्ध प्रतिष्ठयोः देवानंद चेतनानन्दयोः अनुजः असौ स्वपरिवारे कनिष्ठ सदस्यः आसीत्। 9-11 इत्येतत् आसीत् विजयानन्दस्य आद्यं चलचित्रम्। देवानन्दश्च आसीत् तत्र नायकः। विजयानन्दस्य प्रायशः चलचित्राणि देवानन्दस्य अभिनयालङ्कृतानि आसन्। नवकेतन फिल्म्स इति नाममुद्राधीनम् उत्तमोत्तम चलचित्राणां निर्माता विजयानन्दः गाइड चलचित्रेण अनुपमां ख्यातिम् अर्जितवान्। जिस जगह को देखकर परमात्मा की याद आए वो तीर्थ कहलाता है, और जिस आदमी के दर्शन से परमात्मा में भक्ति जागे वो महात्मा कहलाता है। लोकैः अपार प्रशंसया सभाजितम् इदं चलचित्रं चलचित्र विशेषज्ञानामपि कौतुकोद्गारैः वर्धापितम् आसीत्। मानवास्तित्वस्य विश्लेषकम् इदं चलचित्रं सुख्यातलेखकस्य R.K. नारायणस्य अन्यतमम् उपन्यासम् आधृत्य निर्मितमासीत्। लगता है आज हर इच्छा पूरी होगी, पर मजा देखो आज कोई इच्छा ही नहीं रही। गाइड चलचित्रानन्तरं विनिर्मितं तीसरी मंजिल चलचित्रं विजयानन्दस्य रहस्य रोमांचक चलचित्र परंपरायाः प्रवर्तकं परिज्ञायते। वस्तुतः विजयानन्दस्य चलचित्राणाम् अप्रतिम वैशिष्ट्यम् अस्ति सुमधुर संगीत माधुरी, भव्य छायांकनं च। आजा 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 होठों में ऐसी बात में दबा के चली आई, खुल जाए वो ही बात तो दुहाई है दुहाई। अरे हाँ बात जिसमें प्यार तो है जहर भी है। हाय पल भर के लिए कोई हमें प्यार कर ले। ज्वेल थीफ, जॉनी मेरा नाम चलचित्रयोः अपरिमित लोकप्रियता निर्देशकत्वेन विजयानन्दाय अभिनेत्रीरूपेण च देवानन्दाय विपुल प्रतिष्ठा प्रदायिनी सिद्धा। मेरा नाम मोती है, तुम्हारा क्या नाम? जॉनी। 2014 वर्षे फेब्रुवरी मासीये 23 दिने विजयानन्दः पञ्चत्वे निलीनः। स्वीयोत्कृष्ट कार्यार्थम् असौ चिराय संस्मरिष्यते। बाबुल रोए पायल की छम छम, बस इसके सांसों की सरगम, इस दिन तुझे पुकारे मन। विजयानन्द नामा एषः लब्धप्रतिष्ठो निदेशकः इदानीन्तनेऽपि काले चलचित्रजगते संस्मरणीयोऽस्ति। नूनम् इदमेव च तदीयम् असाधारणत्वम्, आनन्दोऽपि विजयश्चापि। विजयानन्द विनिर्मित चलचित्राणि चिराय तदीय वैशिष्ट्यभूतानि लोकस्मरणीयानि च। एवमेव संस्मरणीयं गीतमेकम् अस्मदीयं सांप्रतिक स्पर्धा गीतमस्ति। हम लाए हैं तूफान से किश्ती निकाल के, इस देश को रखना मेरे बच्चों संभाल के। तुम ही भविष्य हो मेरे भारत विशाल के, इस देश को रखना मेरे बच्चों संभाल के। प्रिय दर्शकाः, अस्य च गीतस्य अनुवाद प्रेषणाय सम्प्रति अल्पीयान एव अवधिः अवशिष्टोऽस्ति, तर्हि त्वरया प्रेषणीयः। सममेव च पत्रोल्लेखक्रमे तावत् प्रिया पाण्डेय लिखति
आनन्दितास्मि वार्तावलीं दृष्ट्वा। सम्यक् प्रयासः अयम् अग्रे निरन्तरं चालनीयः। एवं विधैः एव वार्तावल्याः कौतुकपरैः प्रतिस्पन्दनैः आकाश उनियालः, सुज्येष्ठकुमारः, प्रदीपचन्द्रखण्टवालः च निवेदयन्ति यत् वार्तावली समाः कार्यक्रमाः ज्ञानवर्धककार्यक्रमाः भूयो वर्धनीयाः। दर्शकाः, सम्प्रति च सम्प्राप्ता अस्ति अस्याङ्कस्य समापनवेला। शनैः शनैः दृढपदमादधाना इयं वार्तावली लोकानुग्रहम् अनुसृत्य 75तमं क्रमम् आसन्नास्ति। आगामि सप्ताहे एनामेव अमृतपदाधिष्ठितां वार्तावलीम् आदाय पुनरागमिष्यामः। संस्कृति सम्पोषणाय, लोकानां नीरुजाय च नमो नमः। उत्फुल्ल